श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे नवोत्तरशततमः सर्गः। राममहाप्रस्थानम्। प्रभातायान्तु शर्वर्यां पृथुवक्षा महायशाः रामः कमलपत्राक्षः पुरोधसमधाब्रवीत्। अग्निहोत्रं व्रजत्वग्रे दीप्यमानं सहद्विजैः वाजपेयातपत्रं च शोभमानं महापथे। ततो वसिष्ठस्तेजस्वी सर्वं निरवशेषतः चकार विधिवद्धर्मं महाप्रास्थानिकं विधिं। ततः सूक्ष्माम्बरधरः ब्रह्मम् आवर्तयन् परं कुशान् गृहीत्वा पाणिभ्यां प्रसज्य प्रययावथा। अव्याहरन् क्वचित् किञ्चित् निश्चेष्टो निःसुखः पथि निर्जगाम गृहात् तस्मात् दीप्यमान इवांशुमान्। रामस्य दक्षिणे पार्श्वे सपद्माश्रीरुपाश्रिता सव्येतु ह्रीर्महादेवी व्यवसायस्तथाग्रतः। शरा नानाविधाश्चापि धनुरायतमुत्तमं तथायुधानि ते सर्वे ययुः पुरुषविग्रहाः। वेदा ब्राह्मणरूपेण गायत्री सर्वरक्षिणी ओङ्कारोऽथ वषट्कारः सर्वे रामम् अनुव्रताः। ऋषयश्च महात्मानः सर्व एव महीसुराः अन्वगच्छन् महात्मानं स्वर्गद्वारम् अपावृतम्। तं यान्तम् अनुगच्छन्ति ह्यन्तःपुरचराः स्त्रियः सवृद्धबालदासीकाः सवर्षवरकिङ्कराः। सान्तःपुरश्च भरतः शत्रुघ्नसहितो ययौ रामं गतिमुपागम्य साग्निहोत्रम् अनुव्रतः। ते च सर्वे महात्मानः साग्निहोत्राः समागताः सपुत्रदाराः काकुत्स्थम् अनुजग्मुर्महामतिम्। मन्त्रिणो भृत्यवर्गाश्च सपुत्रपशुबान्धवाः सर्वे सहानुगा रामम् अन्वगच्छन् प्रहृष्टवत्। ततः सर्वाः प्रकृतयः हृष्टपुष्टजनावृताः गच्छन्तम् अन्वगच्छन्स्तं राघवं गुणरञ्जिताः। ततः सस्त्रीपुमांसस्ते सपक्षिपशुवाहनाः राघवस्यानुगाः सर्वे हृष्टा विगतकल्मषाः। स्नाताः प्रमुदिताः सर्वे हृष्टाः पुष्टाश्च वानराः दृढं किल किला शब्दैः सर्वं राममनुव्रतम्। न तत्र कश्चित् दीनो वा व्रीडितो वापि दुःखितः हृष्टं प्रमुदितं सर्वं बभूव परमाद्भुतम्।
भूतम् द्रष्टुकामोऽथ निर्यान्तम् रामं जानपदो जनः यः प्राप्तः सोऽपि दृष्ट्वैव स्वर्गायानुगतो मुदा रुक्षवानररक्षांसि जनाश्च पुरवासिनः आगच्छन् परया भक्त्या पृष्ठतः सुसमाहिताः यानि भूतानि नगरेऽप्यन्तर्धानगतानि च राघवं तान्यनुययुः स्वर्गाय समुपस्थितम् यानि पश्यन्ति काकुत्स्थं स्थावराणि चराणि च सर्वाणि रामगमने ह्यनुजग्मुर्हितान्यपि नोच्छ्वसतु तदयोध्यायां सुसूक्ष्ममपि दृश्यते तिर्यग्यो निगताश्चापि सर्वे राममनोव्रताः इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 9-तमः सर्गः।